इन्द्रो विश्वस्य राजति उमासहस्रम् चतुस्त्रिंशस्तबकः हरिणीवृत्तम् प्रार्थना विदितमहिमा विश्वाधानादनेकविधाद्भुतात् प्रथितचरितः सर्वालोकप्रतापविवर्धनात् प्रकटितगुणः पापध्वान्तप्रसारनिरोधनात् प्रदिशतु शिवाहासो भासां निधिः कुशलानि मे हृदि करुणया पूर्णा बाह्वोर्बलेन महीयसा पदकमलयोर्लक्ष्म्या भक्तैर्जनैरुपजीव्यया मुखसितकरे लावण्येन त्रिनेत्रदृशाम्बलम् बहुविदधता काली मातावतात्पदसेविनम् जगदधिपया सिद्धं दोग्ध्र्याथवोतरसज्ञया मुनिजननुतं देवी मन्त्रं जपेद्यदि मानवः अमृतजलदीभूतः पूतः प्रयोगविशेषवित् स इह वसुधा लोके धारा गिरावभिवर्षति इममभिमुखी भूता सातोदरी कमलालया हयगजघटा पूर्णाभ्यर्णं समेत्य निषेवते स विबुधमिदं विश्वं तस्य प्रयाति पुनर्वसम् प्रथितयशसां सिद्धीनां चाप्यमुं भजतेष्टकम् सुविमलधियस्तस्य क्रोधाद्रुगम्बुधुतद्युति रिपुजनवधू गण्डा भोगो भवेदुतपाण्डुरः सपदि भुवनव्याप्तं चाप्तैः प्रमाणपुरःसरम् भणितमजरं भद्रं ज्योतिः परं कृति भासते अदयमरिभिक्रान्ते राष्ट्रे त्वमीश्वरि रक्षिका सुमसरमुखैर्धूते चित्ते त्वमीश्वरि रक्षिका प्रबलदुरितैर्ग्रस्ते वंशे त्वमीश्वरि रक्षिकाप्यसृजति जलं मेघे मोघे त्वमीश्वरि रक्षिका भगवति निजौ साक्षात् पुत्रौ बृहस्पतिपावकौ गणपति गुहावेतौ वेषान्तरौ व्यवहारतः भरतधरणी खण्डे हेतो कुतः कृतसम्भवौ कलकलयुते काले देवी व्यधः कथयद्रुतम् समयमयिते धृत्वा पादाम्बुजं रमणः सुतो गिरिवरगुहास्वन्तं सान्तो नयेद्यदिनाद्भुतम् स्थलविरहतः स्वीयस्थाने किमत्र समागतो न वदसि कुतः कार्यं तस्मै कुलाचलकन्यके परिभणति चेच्छिष्यव्यूहे महाद्भुतसङ्गतिर्जननि रमणो योगीशानस्ततो बहुनो फलम् अमिततमया दृष्टे शक्त्या कदा सरणिं नयेदपथपतितं धात्री लोकं तदेव वदाम्बिके अहमिह कुतो हेतोर्जातो विषण्णतमे स्थले चरणकमलच्छायां मायाधिराग्निविगायते परमकरुणो घोरः शापः किमेष सवित्रिते किमपि भुवि वा कार्यं कर्तुं नियोजितवत्यसि व्रजति विलयं स्नेहो दूरप्रवासवसादिति
प्रवदति बुधः कश्चित् सत्यं प्रभाति तदम्बिके भगवति निजे कुक्षौ जातं दिवो धरणीगतम् स्मृतिसरणितो दूरे हाहाकरोषि वृषा यथा मम तु विमला हृद्या विद्या महेश्वर्या भवन् मनसि च परा चित्रा शक्तिश्चिरन्तनीया भवत् वचसि च महद्भाग्यं श्लाघ्यं यदीड्यतमे भवत् तदयि गलितं मत्तो वित्तत्रयं भवतो भुवि कृतमयि मया पापं घोरं सुकर्म सुसङ्गिनां यदहमदयो विघ्नं नृणां मुहुर्मुहुराचरम् अतिकटुफलं तस्यास्नामिश्रितो नरविग्रहम् प्रमथनृपतेर्जाये माये जनन्यवमामिमम् न भवसि दृशोर्मार्गे लोकाधिराग्निकुतो गिरो न च बहुकृपे स्वप्ने वा त्वं प्रयच्छसि दर्शनम् अपनयसि नो सन्देहं वा परोक्षकृपावसात् अपि सुरनुते लग्ना कार्यान्तरे किमुतादया निरवधि शिवे माहात्म्यं ते भणन्ति महर्षयो मनसि करुणा नन्यूना ते यथा प्रथिता कथाः तदिदमखिलं मिथ्या स्यादित्यसाध्यमुदीरितुम् यदसि विमुखी पुत्रे किं वा भवेदिह कारणम् भुवनभरणं नाल्पं कार्यं न देवि तव क्षणो गुरु च बहुलं कृत्यं नित्यं तवास्ति न तन्मृषा न तव कठिनं मौनं निन्द्यं तथापि न पार्वती स्मर सकृदिमं दीनं पुत्रं तदेव ममाधिकम् न भवति सुधाधारा वर्षादयं मुदितस्तनौ मधुमदमुषां वाचां सर्गान्न चाप्ययमुद्धतः तव पदयुगे निष्ठा लाभान्न तृप्यति चाप्ययम् भगवति चिरात् सन्देशं ते सुतः प्रतिवीक्षते किमिह भुवने कर्तव्यं मे किमर्थमिहागतोऽस्म्यवनि जगतां कं वोपायं श्रये निजशक्तये किमपि स्वान्ते ध्वान्ते यथा परिदृश्यते स्फुटमभयदे वक्तुं किञ्चित् श्रमं त्वमुरीकुरु न मम परमे मुक्तावासा न वा विभवाष्टके न च गजघटा पूर्णायां वा महेश्वरि सम्पदि न च मधुमुचां वाचां सर्गे निरर्गलवैभवे मुनिभुवि कुतो जातः सोऽहं तदेव समीर्यताम् प्रथममनघं वाञ्छां यन्नं सदा रसुतातिथेर्भगवति ततः पादद्वन्द्वे तवा विचलां स्थितिम् अथ सुरजगद्वार्ता ज्ञानं सवित्रि ततः परम् मुनिभुवि भवे हेतुं ज्ञातुं मृगाक्षि पुरद्विषः यदि तव कृपा पुत्रे भक्ते पदाम्बुजवन्दिनी व्रतशतकृशे शीर्षां भोजामृतं त्वयि जुह्वति भरतधरणी सेवालोले भवप्रियभामिनी स्वयमुपदिशामुष्मै योग्यं विधानमनाविलम् जननि जगतां स्वल्पे कामेऽप्ययं त्वयि लम्बते पुरभिदबले मध्ये कामेऽप्ययं त्वयि लम्बते बहुलकरुणे श्रेष्ठे कामेऽप्ययं
त्वयि लम्बते भगवति परे वीते कामेऽप्ययं त्वयि लम्बते तनुभुवि मयि प्रीत्या वाम्ब त्रिलोकविधायिके पदयुगरते वात्सल्याद्वा पुरारि पुरन्द्रिके स्वविमलयसो गानासक्ते कृपावसतोऽथवा परुषमजरे मौनं त्यक्त्वा स्फुटीकुरु मे गतिम् जयतु भरतक्षोणीखण्डं विषादविवर्जितम् जयतु गणपस्तस्य क्षेमं विधातु मनामुनिः जयतु रमणस्तस्याचार्यो महर्षिकुलाचलो जयतु च तयोर्माता पूता महेशविलासिनी गणपतिमुनेरेषा भाषा विदां हृदयङ्गमा सुकविसुहृदः शब्दैरत्युज्ज्वला हरिणीततिः ललितचतुरैर्भावैर्यान्ति सुरूपवनान्तरम् मदयतु मनः कामारातेर्निशान्तमृगीदृशः इति चतुस्त्रिंशस्तबकः इन्द्रो विश्वस्य राजति